सर स्टार्ट कीजिए। थैंक यू। सुप्रभातं प्रिय छात्राः। अद्य स्वयंप्रभा वर्गमध्ये 47,200 संख्याकः विषयः यः वर्तते भारतीयदर्शनं, तत्र च यः 12 पाठः सांख्यदर्शनमिति, तस्मिन् विषये अस्माकम् अद्यतनम् आलोचनम्। इयं च माध्यमिककक्षायाः कृते आलोचना प्रवर्तते। तर्हि अस्मिन् वर्गे सांख्यदर्शनस्य आलोचना भविष्यति। सांख्यदर्शने के विषयाः अद्य अस्माभिः ज्ञास्यन्ते इति चेत् पश्यामः वयं सांख्यदर्शनस्य भूमिका, सांख्यपदस्य अर्थः, सांख्यदर्शने आचार्यपरम्परा, सांख्यमते बन्धमोक्षौ, ततः प्रकृतेः अस्तित्वे युक्तयः, प्रकृतिस्वरूपं प्रकृतेः गुणत्रयं, पुरुषस्य अस्तित्वे युक्तयः, पुरुषस्वरूपं पुरुषबहुत्वं, ततः सांख्यसम्मतानि 25 तत्त्वानि सृष्टिक्रमश्च, ततः सत्कार्यवादः, सांख्यसम्मतं प्रमाणतत्त्वम्। अद्य विषयाः बहवः सन्ति, परन्तु आलोचना सामान्यतः प्रवर्तते, यतः एतत् माध्यमिककक्षायाः कृते। वयं जानीमहे यत् 6 आस्तिकदर्शनानि सन्ति, 3 च नास्तिकदर्शनानि। 6 भारतीयेषु आस्तिकदर्शनेषु सांख्यदर्शनम् अन्यतमम्। सांख्यदर्शनस्य प्रवक्ता भवति आचार्यः कपिलः। आचार्यः कपिलः किं कृतवान्? सः सांख्यसूत्राणि विरचयामास। परन्तु इदम् अस्माकं दौर्भाग्यं यत् तानि सूत्राणि न इदानीं ग्रन्थाकारेण लभ्यन्ते। इतस्ततः ग्रन्थेषु, टीकासु सूत्राणाम् उद्धृतिः लक्ष्यते। क्वचित् मूले मूलाभावाद् अमूलं मूलम् इति वाचस्पतिकृतायां सांख्यतत्त्वकौमुद्याम् एवं बहुत्र टीकासु तानि सूत्राणि विक्षिप्ततया सुलभानि। अयं च कपिलः आदिविद्वान् इति श्रुतिषु कथ्यते। उच्यते ऋषिं प्रसूतं कपिलं यस्तमग्रे ज्ञानैर्बिभर्ति जायमानं च पश्येत् इति श्वेताश्वतर उपनिषदि। भगवद्गीतासु अपि उच्यते सिद्धानां कपिलो मुनिः इति। मत्स्यपुराणे सांख्यदर्शनेन सह कपिलस्य संयोगः साक्षादुच्यते। सांख्यं संख्यात्मकत्वाच्च कपिलादिभिरुच्यते इति। बुद्धजन्मनः प्रागपि, नाम ख्रीष्टपूर्व 6ठ शताब्द्याः प्रागपि सांख्यशास्त्रं प्रचलितमासीत् इति इदं दर्शनं सुप्राचीनं। किञ्च यादृशी पदार्थपरम्परा, तत्त्वपरम्परा सांख्यदर्शने दृश्यते, कठोपनिषदि अपि महतः परमव्यक्तम् अव्यक्तात् पुरुषः परः अथवा इन्द्रियेभ्यः पराह्यर्थार्थेभ्यश्च परं मनः इत्यादयः मन्त्राः, तत्रापि सांख्यदर्शनस्य चित्रं सुलभम्। अतः सांख्यदर्शनं सुप्राचीनम् इति वक्तुं शक्यते। सांख्यदर्शनस्य एवं विधं नाम किमर्थम् इति चिन्तनीयम्। संख्यापदात् सांख्यपदस्य उत्पत्तिः। इदानीं संख्यापदस्य कः अर्थः इति चेत्
संख्यायते अनया इति विग्रहे संपूर्वकात् ख्या धातोः करणे अङ् प्रत्यये ततः स्त्रीत्वविवक्षायां टाप् प्रत्यये संख्या इति पदं निष्पद्यते। संख्या शब्दस्य अर्थः भवति सम्यग् विचारः। संख्या शब्दस्य कः अर्थः? सम्यग् विचारः। सम्यग् विचारः भवति संख्या शब्दस्य अर्थः। अमरकोशे उच्यते चित्ता भोगा मनस्कारश्चर्चा संख्या विचारणा। पुनः लभ्यते अमरकोशे संख्यावान् पंडितः कविः। संख्या सम्यग् विचारः अस्ति अस्मिन् इति विग्रहे संख्या शब्दात् अण् प्रत्यये सांख्य इति पदं निष्पद्यते। अथवा सम्यक् ख्यायते प्रकाश्यते वस्तुतत्त्वम् अनया इति संख्या इति विग्रहे निष्पन्नस्य संख्या शब्दस्य सम्यक् ज्ञानम् इत्यर्थोऽपि कल्प्यते श्रीधरस्वामी प्रभृतिभिः आचार्यैः। परन्तु सांख्य शब्दस्य संख्या इति यः प्रसिद्धः अर्थः तमेव अर्थम् अङ्गीकृत्य अपि अर्थः प्रतिपादितः सांख्य शब्दस्य। कुतः कथं तत् शक्यते? सांख्य दर्शने 25 तत्त्वानि प्रपञ्चितानि एवं 25 संख्यया सह सम्बन्धवशात् अस्य शास्त्रस्य सांख्यम् इति नाम इति केचन आमनन्ति। उक्तं च महाभारते संख्यां प्रकुर्वते चैव प्रकृतिं च प्रचक्षते तत्त्वानि च 24 तेन सांख्यं प्रकीर्तितमिति। वस्तुगत्या सम्यक् ज्ञानं प्रायः प्रसिद्धेषु सर्वेषु एव शास्त्रेषु दीयते। अतः सर्वेषामेव शास्त्राणां सांख्यमिति नाम नास्ति। अतः सांख्यमिति यदिदं नाम यदिदं शास्त्रं तद् योगरूढम् इति चिन्तनीयं। तत् कपिलप्रणीतं शास्त्रमेव बोधयति। अतः सांख्यपदं योगरूढम्। सांख्यदर्शने आचार्यपरम्परा द्रष्टव्या। कुतः सांख्यदर्शनस्य आरम्भः, ततः कथं सांख्यदर्शनस्य विस्तारः, के आचार्याः, के च तत्र ग्रन्थाः, अस्मिन् विषये आलोचना अपेक्षते। नो चेत् ज्ञातुमेव न शक्यते किं तावत् सांख्यदर्शनं, कुत्र गत्वा सांख्यदर्शनस्य तत्त्वानि वयं द्रष्टुं शक्नुमः। सांख्यदर्शनस्य प्रवक्ता भवति आचार्यः कपिलः। कपिलः एतत् शास्त्रं तस्य शिष्याय आसुरये पाठयामास। आसुरिः स्वशिष्याय पञ्चशिखाय एतत् शास्त्रं पाठितवान्। पञ्चशिखात् परम् आचार्यपरम्परा, सांख्यदर्शनस्य आचार्यपरम्परा न लभ्यते। ततः परं यः ग्रन्थः अस्माकं दृष्टिपथम् आयाति सः ग्रन्थः भवति ईश्वरकृष्ण रचिता सांख्यकारिका। द्वितीयख्रीष्टाब्दे लभ्यते। 200 नाम ख्रीष्टजन्मनः 200 वत्सरमध्ये तत् रचितम् इति चिन्त्यते। तस्य उपरि गौडपादकृतं गौडपादभाष्यं वर्तते, राजकृतं राजवार्तिकं वर्तते, वाचस्पतिमिश्रस्य तत्त्वकौमुदी वर्तते, माठराचार्यस्य माठरवृत्तिः वर्तते सांख्यकारिकायाः उपरि। शङ्कराचार्यादिभिः यदैव खण्डनं कृतं सांख्यदर्शनस्य, सांख्यकारिकाम् आधारीकृत्य एव कृतम्। अतः सांख्यकारिका सांख्यदर्शने महत् गुरुत्वम् आवहति। ततः सांख्यप्रवचनसूत्रं वर्तते, अज्ञातलिखितं सांख्यप्रवचनसूत्रम्। सांख्यप्रवचनसूत्रस्य उपरि अनिरुद्धकृता सांख्यप्रवचनसूत्रवृत्ति, विज्ञानभिक्षुकृतं सांख्यप्रवचनभाष्यम्। वृत्तिभाष्यादयः अपि अत्र वर्तन्ते। विज्ञानभिक्षुलिखितः सांख्यसारः अपि प्रसिद्धः, अज्ञातलिखिता युक्तिदीपिका अपि सांख्यदर्शने सुप्रसिद्धा। युक्तिदीपिका महान् एकः ग्रन्थः। सीमानन्दकृतं सांख्यतत्त्वविवेचनमपि तत्त्वजिज्ञासुभिः द्रष्टव्यं भवति। भाबागणेशकृतं सांख्यतत्त्वयथार्थदीपनमपि
किञ्चित् अस्माकं दृष्टिम् आकर्षति। अतः एते ग्रन्थाः, एते आचार्याः साङ्ख्यदर्शने लभ्यन्ते। येषां ग्रन्थाः सुलभाः, येषां ग्रन्थाः न सन्ति, नामतः उल्लिखिताः, ते बहवः वर्तन्ते। तत्र बार्षगण्यः एवं याज्ञवल्क्यः, बहूनि नामानि तत्र वर्तन्ते, परन्तु येषां ग्रन्थाः न सुलभाः, न लभ्यन्ते। साङ्ख्यमते मूलं तावत् तत्त्वद्वयमस्ति, प्रकृतिः पुरुषश्च। एतत् बहु सारल्येन बोद्धुं शक्यते। कथं? यदेव जडं तदेव प्रकृतिकुक्षौ अन्तर्भवति, यदेव चेतनं सः पुरुषः। अस्मिन् जगति द्विविधः एव पदार्थः दृश्यते, चेतनः, जडश्च। इदानीं जडभूतं यद्यदेव वस्तु सर्वं प्रकृतेः अन्तर्भूतं पुरुषः भवति, चेतनः। यथा पुरतः दृश्यते यत् शय्या, व्यजनं, पिञ्जपटलं, सङ्गणकम् अखिलं भवति प्रकृतेः कार्यम्। अहं पुरुषः, अहं चेतनः, इदं शरीरमपि प्रकृतेः कार्यं जडम्, इन्द्रियाणि अपि जडानि, मनः अपि जडम्। यः चेतनः पुरुषः स एव एकः वर्तते, यः जडविपरीतः वर्तते। अयं च यः पुरुषः सः नित्यमुक्तः, तस्य बन्धनं वस्तुगत्या न भवति, तस्य बन्धनं वस्तुगत्या न सम्भवति। अयं पुरुषः साक्षी, चेता, केवलः, निर्गुणः, सः तदेव तस्य स्वरूपं, बन्धनं दुःखं तस्य स्वरूपं नास्ति। प्रकृतेः कार्यं भवति बुद्धिः, प्रकृतेः बुद्धितत्त्वम् उत्पद्यते। बुद्धितत्त्वं भवति आदर्शवत्, स्वच्छं, तत् प्रतिबिम्बं ग्रहीतुं समर्थं वर्तते। इदानीं यदा बुद्ध्या सह पुरुषस्य सम्बन्धः भवति, तदा बुद्धौ पुरुषस्य प्रतिबिम्बम् आगच्छति। पुरुषः बुद्ध्या सह तदा तादात्म्यम् अनुभवति। अहं बुद्धिः भिन्नौ इति नैव चिन्तयितुं पारयति। तदा बुद्धिगतं सुखदुःखादिकं पुरुषे आरोपितं भवति। यथा यदि मम पुरतः एकः आदर्शः वर्तते, मिरर्, एकः आदर्शः वर्तते, अहम् आदर्शे मुखं पश्यामि। इदानीं यदि आदर्शमध्ये मालिन्यं स्यात्, यदि मिरर् मध्ये मालिन्यं स्यात्, तर्हि तत् मम मुखप्रतिबिम्बे भासते। अहं च चिन्तयामि मम मुखे मालिन्यम् इति। वस्तुगत्या मम मुखे मालिन्यं नास्ति, मालिन्यमस्ति आदर्शे। तथैव पुरुषः शुद्धः, पुरुषः केवलः, निर्गुणः, सुख दुःख रहितः। परन्तु यदा बुद्ध्या सह तस्य तादात्म्यं भवति, कल्पितं तादात्म्यं, भ्रामिकं तादात्म्यं, तदा बुद्धिगतं सुखदुःखादिकं, बुद्धिगतः बन्धमोक्षादयः, बुद्धिगताः बन्धमोक्षादयः पुरुषः आत्मनः इति चिन्तयति। अतः प्रकृतेः कार्यभूतायां बुद्धौ पुरुषस्य अभेदाभिमानवशात् बुद्धिगत सुखदुःखानि पुरुषे आरोपितानि भवन्ति। न युक्ततया, न वास्तविकतया, परन्तु आरोपिततया वर्तन्ते सुखदुःखादिकं पुरुषे। एवं भ्रमकारणात् पुरुषस्य सुखदुःखसम्बन्धः स एव बन्धः। स च बन्धः बुद्धिपुरुषयोः पार्थक्यज्ञानस्य अभावात्। यदा च पुरुषः बुद्ध्या सह
आत्मनः भेदं जानाति। यदा पुरुषः जानाति अहं भिन्नः, बुद्धिः भिन्ना, तदा बुद्धिगतसुखदुःखानि पुरुषः आत्मनः सुखदुःखमिति न चिन्तयति। तदा पुरुषः स्वस्वरूपे प्रतिष्ठितो भवति, तदा द्रष्टुः स्वरूपे अवस्थानम्। यावत्कालपर्यन्तं पुरुषः प्रकृत्या सह आत्मनः पार्थक्यं न जानाति तावत्कालमेव सुखदुःखाद्यनुभवः, तावत्कालमेव बन्धः। यदा च पार्थक्यज्ञानं जायते तदा पुनः बन्धस्य अवकाशः नास्ति, तदा पुरुषः स्वस्वरूपे प्रतिष्ठितः भवति। अतः बुद्धिपुरुषयोः अथवा प्रकृतिपुरुषयोः पार्थक्यज्ञानमेव मोक्षकारणम्। इदं पार्थक्यज्ञानमेव कदाचित् सत्त्वपुरुषान्यताख्याति, कदाचित् विवेकधी इत्यादि पदैः उच्यते। तर्हि सांख्यमते कथं मोक्षः? सांख्यमते प्रकृतिपुरुष पार्थक्यज्ञानात्, प्रकृतिपुरुषविवेकज्ञानात् मोक्षः भवति। तर्हि सांख्यमते कथं बन्धः? बुद्धिपुरुषयोः अथवा प्रकृतिपुरुषयोः तादात्म्य अभिमानवशात् बन्धः भवति। प्रकृतिपुरुषयोः पुरुषः यदा प्रकृत्या सह अथवा प्रकृतिकार्येण बुद्ध्या सह स्वस्य अभेदं चिन्तयति, स्वस्य अभेदम् अभिमन्यते, तदा एव तस्य बन्धः। यदा बुद्धितत्त्वेन सह स्वस्य पार्थक्यं जानाति तदा एव मोक्षः इति बहु सरलतया वक्तुं शक्यते। उच्यते च तस्मान्न बध्यते मुच्यते नापि संसरति कश्चित्, संसरति बध्यते मुच्यते च नानाश्रया प्रकृतिः। अतः प्रकृतेः एव बन्धः, प्रकृतेः एव मोक्षः। तच्च पुरुषे आरोप्यते। कथं? पुरुषस्य बुद्ध्या सह तादात्म्य अभिमानवशात्। यतः पुरुषः बुद्ध्या सह स्वस्य अभेदं चिन्तयति, तस्मादेव बुद्धौ विद्यमानौ बन्धमोक्षौ पुरुषस्य इति आपातज्ञानं भवति। इदानीम् अस्माभिः उक्तं यत् सांख्यदर्शने तत्त्वद्वयमस्ति, नित्यं तत्त्वद्वयम्। एकं भवति, एका भवति प्रकृतिः, अपरः भवति पुरुषः। परन्तु प्रकृतिः अस्ति इत्यत्र किं प्रमाणम्? भिन्नग्रहस्य प्राणिनः सन्ति इत्यदि अहं कथयामि, अवश्यमेव प्रश्नः स्यात्, किं तत्र प्रमाणं? तदा मया प्रमाणं वक्तव्यम्। ईश्वरः अस्ति, किं तत्र प्रमाणं? बहवः आचार्याः प्रमाणानि, भूयांसि प्रमाणानि प्रदर्शितवन्तः। तर्हि प्रकृतिः अस्ति, अत्र किं प्रमाणम्? प्रकृतेः अस्तित्वे युक्तयः सन्ति। उच्यते प्रकृतिर्हि सूक्ष्मा, अतः तस्य प्रत्यक्षं न भवति। परन्तु तेन इदं न चिन्तनीयं यत् तस्य अभावः अस्ति इति। सूक्ष्माः बहवः विषयाः सन्ति, परन्तु न तेन तेषाम् अभावः वक्तव्यः। प्रकृतेः अस्तित्वे इमाः युक्तयः भवन्ति। तत्र भेदानां परिमाणात् समन्वयात् शक्तितः प्रवृत्तेश्च कार्यकारणविभागात् अभिभागात् वैश्वरूप्यस्य इति वर्तते कारिका। तत्र भेदानां परिमाणात्, भेदाः नाम कार्यजातं। प्रकृतेः उत्पन्नानि यानि कार्याणि सर्वमेव अव्यापी भवति, व्यापी न भवति। अतः तेषां कारणभूतम् अवश्यं किञ्चित् स्यात् यद्व्यापी भवति। अतः यतः कार्याणि अव्यापीनि, कार्याणां परिमाणमस्ति, अतः तेषां कार्यभूतं व्यापी किञ्चित् स्यात्। किञ्च जगति यद्यदेव दृश्यते तत्र सुख दुःख मोह समन्वयः दृश्यते, सत्त्वरजस्तमसां समन्वयः दृश्यते।
अखिलम् एव कार्यजातं सत्त्वरजस्तमोमयम्। अतः एतेषां कारणरूपम् अवश्यं किञ्चित् स्यात्, यदपि सत्त्वरजस्तमोमयम्। अनया युक्त्या अपि प्रकृतिः सिद्ध्यति। इदं च द्वितीयं समन्वयात् इति। शक्तितः प्रवृत्तेः इति तृतीया युक्तिः। इदानीम् अहं बृहत् एकं शिलाखण्डं स्थानात् स्थानान्तरं नेतुं न शक्तः। कुतः? मम शक्तिः नास्ति, तावती शक्तिः नास्ति। इदानीं कार्यम् उत्पन्नं चेत् तस्य कार्यस्य उत्पादने शक्तिविशिष्टं किञ्चित् कारणम् अवश्यं तिष्ठेत्। इदानीम् इदं जगत् समुत्पन्नं, पुरतः जडम् इदं जगत् दृश्यते, सुखदुःखमोहात्मकम्। अतः अवश्यमेव एतन्निर्माणशक्तिविशिष्टं किञ्चित् कारणं स्यात्। शक्तिं विना न हि कार्यम् उत्पद्यते, शक्तिश्च आश्रयं विना न तिष्ठति। अतः अवश्यम् एव शक्तिविशिष्टं किञ्चित् कारणं स्यात्, या च प्रकृतिः एव भवति इति तृतीया युक्तिः। सृष्टिकाले कारणात् कार्यम् उत्पद्यते, प्रलयकाले अखिलं कार्यं कारणे लीयते इति आधारीकृत्य अन्तिमं युक्तिद्वयम्। कारणात् कार्यविभागः सृष्टिकाले भवति, किञ्च प्रलयकाले सर्वेषामेव कार्याणां विश्वरूपाणां वैश्वरूप्यस्य कार्यस्य अविभागः भवति, ऐक्यं भवति कारणे। अतः अवश्यमेव किञ्चित् कारणं तिष्ठेत्, यस्माद् विभागेन सृष्टिः, अविभागेन च प्रलयः। अतः अवश्यमेव प्रकृतिः अङ्गीकरणीया भवति। अतः आभिः युक्तिभिः इदं प्रतिपादितं यत् प्रकृतिः अस्ति। तर्हि प्रकृतेः किं तावत् स्वरूपं बहु आलोचनीयमस्ति, अतः मया संक्षेपेण अत्र उच्यते। प्रकृतिः हेतुरहिता भवति। यदि प्रकृतेः अपि कारणम् अङ्गीकरणीयं स्यात्, तर्हि तस्यापि कारणम् अङ्गीकरणीयं स्यात्, तस्यापि कारणम् अङ्गीकरणीयं स्यात् इति अनवस्थादोषः आपतेत्। अतः प्रकृतेः किमपि कारणं नास्ति। मूले मूलाभावात् अमूलं मूलं, यच्च मूलं, या च मूला प्रकृतिः, तस्य पुनः मूलं न अनुसन्धेयम्। अतः प्रकृतिः कारणरूपा अस्ति, कार्यरूपा नास्ति। प्रकृतेः कारणं नास्ति, तस्मात् सा प्रकृतिः, तस्मात् सा मूलप्रकृतिः इति कथ्यते। मूला चासौ प्रकृतिश्चेति मूलप्रकृतिः। सा च प्रकृतिः नित्या भवति, सा च प्रकृतिः व्यापिनी भवति, सा प्रकृतिः अखिलं कार्यजातं व्याप्य तिष्ठति। अत्र सर्वं नपुंसकलिङ्गे अस्ति। प्रकृतेः अपरं नाम भवति प्रधानम्। अतः तत् प्रधानम् अङ्गीकृत्य तस्य विशेषणरूपेण एतदखिलं प्रस्तुतं। किञ्च व्यक्तं तथा प्रधानं तद्विपरीतस्तथा च पुमान्, तत्र प्रधानम् इति पदमस्ति, तस्य विशेषणरूपेण एतदखिलं वर्तते। अतः चिन्ता न करणीया यत् प्रकृतिः स्त्रीलिङ्गे अस्ति, अत्र कथं नपुंसकलिङ्गे अस्ति। प्रकृतिः निष्क्रिया भवति। अरे कथं प्रकृतिः निष्क्रिया? प्रकृतेः कार्यजातम् उत्पद्यते, अतः प्रकृतौ परिणामक्रिया वर्तते एव किल। अत्र उत्तरं भवति आम्, प्रकृतौ परिणामक्रिया वर्तते, परन्तु तस्य निष्क्रियत्वं किम् आधारीकृत्य, कां क्रियाम् आधारीकृत्य शास्त्रेषु प्रतिपादितम् इति चेत् परिस्पन्दरूपक्रियाम् आधारीकृत्य। प्रकृतौ परिस्पन्दरूपा क्रिया न तिष्ठति, अतः सा निष्क्रिया इति उच्यते। परिणामक्रिया प्रकृतौ अङ्गीक्रियते। प्रकृतिः एका भवति, किञ्च प्रकृतिः अनाश्रिता। कुतः अनाश्रिता?
कार्यं कारणे आश्रितं भवति। प्रकृतिः कार्यरूपं नास्ति, अतः कस्मिंश्चिदपि आश्रये अस्य अवस्थितिः न अङ्गीकरणीया। प्रकृतिः अलिङ्गा, कार्यजातं लिङ्गं भवति, कार्यजातं कारणम् अनुमापयति। प्रकृतिः कार्यं नास्ति, अतः तत् लिङ्गमपि नास्ति। प्रकृतेः अवयवाः न सन्ति। अरे कथम् अवयवाः न सन्ति? श्रुतं किल यत् सत्त्वरजस्तमो गुणात्मिका भवति प्रकृतिः। सत्त्वरजस्तमो गुणात्मिका भवति प्रकृतिः। तर्हि सत्त्वं रजः तमः एते अवयवाः प्रकृतेः न, एते स्वरूपभूताः। तत्र अवयवस्थले प्राप्तिः, प्राप्तिप्रसङ्गः आयाति। अत्र तादृश अप्राप्तपूर्विका प्राप्तिः अत्र नास्ति। तादृशसंयोगः, अवयवसंयोगः अत्र न चिन्तनीयः। अतः प्रकृतेः अवयवाः न सन्ति, प्रकृतिः निरवयवा भवति। किञ्च प्रकृतिः कार्यजनने स्वतन्त्रा भवति। इतरेषु दर्शनेषु जडस्य कार्यजननस्वातन्त्र्यं न अङ्गीक्रियते, परन्तु साङ्ख्यदर्शने प्रकृतेः कार्यजनने स्वातन्त्र्यम् अङ्गीक्रियते। अतः प्रकृतिः स्वतन्त्रा भवति। किञ्च प्रकृतिः त्रिगुणात्मिका भवति। अस्माभिरुक्तं सत्त्वं रजः तमः इति गुणत्रयात्मिका भवति प्रकृतिः। प्रकृतिः अविवेकी भवति। तस्य स्वकार्येभ्यः विवेकः नास्ति। स्वकार्येभ्यः विवेकः नाम प्रकृतिः कारणरूपा अस्ति। प्रकृतेः यद्यदेव कार्यम् उत्पद्यते महदहङ्कारादिकं तदखिलं प्रकृतेः न भिन्नम्। अतः प्रकृतेः अविवेकित्वम् अङ्गीक्रियते स्वकार्येभ्यः। अयं च प्रकृतिः विषयः भवति। कीदृशः विषयः? बाह्यविषयः। यथा बौद्धाः मानसिकं विज्ञानाकारं विषयम् अङ्गीकुर्वन्ति, तथा प्रकृतिः नास्ति। प्रकृतिः बाह्यविषयः भवति। किञ्च प्रकृतिः सामान्यरूपा भवति। कुतः? यतः बहुभिः पुरुषैः समाना एव प्रकृतिः अङ्गीक्रियते। अतः प्रकृतिः सामान्यरूपा भवति। प्रकृतिश्च जडा, अतः प्रकृतिः अचेतना इति उच्यते। किञ्च प्रकृतेः प्रसवधर्मित्वम् अस्ति। यतः प्रकृतिः अखिलं कार्यजातं प्रसूते, अतः प्रकृतेः प्रसवधर्मित्वम् अङ्गीक्रियते। एवं प्रकृतेः स्वरूपं तदीय गुणजातैः प्रस्तुतम् ईश्वरकृष्णविरचितायां साङ्ख्यकारिकायाम्। इदानीं प्रकृतेः गुणत्रयं वयम् आलोचयामः। प्रकृतौ गुणत्रयं वर्तते। अस्माभिरुक्तं सत्त्वं रजः तमः इति गुणत्रयं। तस्य साम्यावस्था भवति प्रकृतिः। यदा गुणानाम् अनुपातः समाना एव अस्ति, 1:1:1, नाम यावत् परिमाणं सत्त्वं तावत् परिमाणमेव रजः, तावत् परिमाणमेव तमः, एवं साम्यावस्था यदा भवति सा अवस्था भवति प्रकृति अवस्था। यदा च तस्यां साम्यावस्थायां विकृतिः आगच्छति, साम्यावस्था विघ्निता यदा भवति तदा सृष्टिः भवति। अतः गुणत्रय साम्यावस्था भवति प्रकृतिः। इदानीं गुणानां स्वरूपं किमुच्यते? उच्यते प्रीत्य प्रीति विषादात्मकाः। प्रीति अप्रीति विषादात्मकाः। सत्त्वगुणः भवति प्रीत्यात्मकः, रजोगुणः भवति दुःखात्मकः अप्रीत्यात्मकः, तमोगुणः भवति विषादात्मकः। किञ्च एते प्रकाशप्रवृत्तिनियमार्थाः। सत्त्वगुणः भवति प्रकाशार्थः, प्रकाशं जनयति, विषयं प्रकाशयति। रजोगुणः प्रवृत्तिं जनयति, तमोगुणः नियमनं करोति। किञ्च एते अन्योन्य अभिभव आश्रय जनन मिथुन वृत्तयश्च। एते एकः अपरम् अभिभूय कदाचित् वर्तते, एकः अपरम् आश्रित्य कदाचित् वर्तते,
एकः अपरस्य जनने सहायतां करोति, एवं प्रकारेण एतेषां वृत्तिः, एतेषां स्थितिः भवति। इदानीं गुणाः कथं तिष्ठन्ति इति चेत् अन्योन्य अभिभव आश्रय जनन मिथुन वृत्तयः एते भवन्ति। एवं प्रकारेण एते तिष्ठन्ति। कदाचित् एकः अपरम् अभिभूय तिष्ठति, कदाचित् एकः अपरम् आश्रित्य तिष्ठति, एकः अपरस्य जनने नाम अपरस्य आविर्भावे सहायतां करोति। एवं प्रकारेण एतेषां स्वरूपम् आलोच्यते। इदानीं गुणानां किं तावत् स्वरूपम् उच्यते? सत्त्वगुणः यः भवति सः लघुः भवति, प्रकाशकश्च भवति। सत्त्वगुणः लघुः भवति, प्रकाशकश्च भवति। अतः सत्त्वगुणेन निर्मितानि यानि तानि विषयं प्रकाशयति। इन्द्रियाणि, ज्ञानेन्द्रियाणि, मनः सत्त्वगुणात् आरब्धानि। अतः एतानि लघु भवन्ति, किञ्च प्रकाशकार्यमपि कुर्वन्ति। रजोगुणः उपष्टम्भकं नाम प्रवर्तकं भवति। रजोगुणः नास्ति चेत् प्रवृत्तिः न भवति, किञ्च रजोगुणः चलः भवति। सः चञ्चलः अस्ति, सः विषयेषु प्रवृत्तौ सहायतां जनयति। तमोगुणः कीदृशः? तमोगुणः कीदृशमस्ति? तमोगुणः भवति गुरुवरणकं च। गुरु नाम तस्य वेट् अस्ति, तस्य गुरुत्वम् अस्ति। यथा सत्त्वं लघु, तस्य विपरीतं भवति तमः। तमः गुरु अस्ति, किञ्च आवृणोति, विषयम् आवृणोति, आवरकं भवति। अतः एवम् उच्यते, सत्त्वं लघु प्रकाशकम् इष्टम् उपष्टम्भकं चलं च रजः गुरुवर्णकम् एव तमः प्रदीपवच्च अर्थतो वृत्तिः। इदानीम् उच्यते यत् आम् गुणत्रयं परस्पर विरोधी खलु। सत्त्वं लघु भवति, तमः गुरु भवति। सत्त्वं प्रकाशकं भवति, तमः वर्णकं भवति। रजः प्रवर्तकं भवति, चञ्चलं भवति। तथा नास्ति सत्त्वं तमश्च। तर्हि परस्पर विरोधिनः एते गुणाः कथं कार्यं साधयन्ति? तदा लौकिक उदाहरणेन अत्र उच्यते। आम् सत्यं गुणत्रयं परस्पर विरोधी, परन्तु यथा प्रदीपे वर्तिः, तैलं, किञ्च वह्निः, एतत् अखिलं सम्भूय एव प्रकाशक्रियां जनयति। इदानीं वर्तिः किं करोति? तैलं शोषति। वह्निः किं करोति? वर्तिं तैलं च नाशयति। अतः वर्तितैलवह्नीनां परस्परविरोधः अस्ति। तथापि शिखारूपकार्यं सम्पाद्य प्रकाशकार्यं सम्पादयन्ति एते। एवं गुणत्रयं परस्परविरोधी अपि पुरुषस्य भोगापवर्गार्थं प्रवर्तते। प्रकृतिः पुरुषस्य भोगाय अपि प्रवर्तते, अपवर्गाय अपि प्रवर्तते। पुरुषस्य भोगमपि जनयति, पुरुषस्य अपवर्गमपि जनयति। अतः प्रकृतेः महद्गुरुत्वं सांख्यदर्शने। यथा नर्तकी यावत् कालपर्यन्तं रङ्गं चलति तावत् कालपर्यन्तम् अभिनयं करोति, ततः निवर्तते। एवं प्रकृतिः अपि यावत् कालं पुरुषस्य भोगः तावत् कालं भोगयोग्यं पदार्थजातम् उत्पाद्य ततः परं तस्य कृते विरमति, तस्य कृते विरमति। तर्हि एवं प्रकृतेः आलोचना अस्माभिः कृता। प्रकृतेः अस्तित्वे का युक्तयः, प्रकृतेः किं तावत् स्वरूपं, प्रकृतौ विद्यमानं यद् गुणत्रयं, तेषां गुणानां किं तावत् स्वरूपम्, अस्मिन् विषये अस्माभिः आलोचनं कृतम्। इदानीं पुरुषविषये आलोचनं कुर्मः। पुरुषः अस्ति, अत्र किं प्रमाणम्? अत्र उच्यते पुरुषस्य अस्तित्वे युक्तयः। अत्र संघातपरार्थत्वात् त्रिगुणादिविपर्ययाद् अधिष्ठानात् पुरुषोऽस्ति भोक्तृभावात् कैवल्यार्थं प्रवृत्तेश्च इति सांख्यकारिका। तत्र किमुच्यते? संघातपरार्थत्वात्। लोके यत्र एव संघातः दृष्टः, समूहः दृष्टः, सः समूहः परार्थमेव प्रवर्तते। अपरस्य
प्रयोजनसिद्धये एव प्रवर्तते। यथा रथे चक्रं भवति, रथस्य देहः भवति, छत्रं भवति, एतदखिलस्य सङ्घातः भवति रथः। रथः कस्य प्रयोजनं साधयति? स्वस्य प्रयोजनं साधयति न, रथे आरूढः यः वर्तते तस्य प्रयोजनं साधयति। इदं शरीरं कार्यकरण सङ्घातविशिष्टमिदं शरीरं कस्य प्रयोजनं साधयति? शरीरे विद्यमानस्य पुरुषस्य जीवात्मनः प्रयोजनं साधयति। अतः सङ्घातः यत्र दृश्यते तद् अखिलम् अपरस्य प्रयोजनं साधयति। इदानीं प्रकृतिः सङ्घातरूपा अस्ति सत्त्वरजस्तमसाम्, अतः अवश्यमेव प्रकृतिः अपरस्य कस्यचित् कार्यं साधयति, सः अन्वेष्टव्यः, सः भवति पुरुषः। किञ्च त्रिगुणादि विपर्ययः दृश्यते। इदानीं गुणत्रयं वर्तते चेत् गुणत्रयरहितमपि तत्त्वम् अवश्यं स्यात्। अखिलं गुणत्रयात्मकं चेत् अवश्यमेव गुणत्रयरहितमपि तत्त्वम् अङ्गीकरणीयम्। अतः अत्र पुरुषः अङ्गीक्रियते। तृतीयं भवति अधिष्ठानात्। इदानीं चैतन्यम् अधिष्ठाय एव अखिलं कार्यं प्रवर्तते, सर्वत्र एव भवति। अतः किञ्चित् अधिष्ठानम् अवश्यम् अङ्गीकरणीयं, स च भवति पुरुषः। भोक्तृभावात् अवश्यमेव प्रकृतिः भोग्यं निर्माति। इदानीं यदि भोक्ता एव न तिष्ठेत् तर्हि भोग्यवस्तुभिः किं स्यात्? तेषां भोग्यत्वमेव न स्यात्। अतः अवश्यमेव पुरुषस्य अङ्गीकारः करणीयः भवति। इदानीं कैवल्यार्थं प्रवृत्तेः च शास्त्राणि कैवल्यं मोक्षं प्रतिपादयन्ति। महर्षीणां च कैवल्यलाभे प्रवृत्तिः दृश्यते। अतः कैवल्यार्थं शास्त्राणां महर्षीणां च प्रवृत्तिदर्शनात् अवश्यमेव मोक्षलाभार्थं कश्चित् तिष्ठेत्। प्रकृतेः बन्धमोक्षो न स्तः। अतः अनयापि युक्त्या पुरुषस्य अस्तित्वम् अङ्गीक्रियते। एवं पुरुषस्य अस्तित्वे एताः युक्तयः भवन्ति। इदानीं पुरुषः कीदृशः? अत्र उच्यते पुरुषः भवति द्रष्टा, अकर्ता, साक्षी, केवलः, मध्यस्थः च। पुरुषः कथं द्रष्टा? चेतनत्वात्। अयं पुरुषः चेतनः भवति, अतः सः द्रष्टा भवति। अयं पुरुषः कर्ता नास्ति। कुतः? किं तावत् कर्तृत्वं? कार्यानुकूल ज्ञान चिकीर्षा कृतिमत्वं। कार्यनिर्माणाय ज्ञानमपेक्षितं, कार्यनिर्माणाय निर्माणेच्छा द्रष्टव्या, किञ्च कार्यानुकूल कृतिः अपि द्रष्टव्या। इदानीं यदा कुम्भकारः घटं निर्माति तदा घट निर्माणाय यत् ज्ञानमपेक्षितं तत् तस्य अस्ति, तस्य घटनिर्माणाय इच्छा अस्ति, किञ्च घटनिर्माणाय यादृशः प्रयत्नः करणीयः तादृशं प्रयत्नमपि तस्मिन् दृश्यते। तेन एव घटस्य निर्माणं भवति। अतः कर्तृत्वं नाम कार्यानुकूल ज्ञान चिकीर्षा कृतिमत्वम्। इदानीं पुरुषः ज्ञानवान् न भवति। कुतः? पुरुषः ज्ञानस्वरूपः अस्ति। यतः चिकीर्षा कृतिः एतौ अन्तःकरणस्य धर्मौ, पुरुषस्य धर्मः नास्ति। अतः पुरुषे ज्ञानं न सम्भवति, पुरुषे चिकीर्षा कृतिश्च न स्तः। अतः पुरुषे ज्ञानाभावात्, चिकीर्षाभावात्, कृतेश्च अभावात् कर्तृत्वम् अङ्गीकर्तुमेव न शक्यते। अतः पुरुषः कर्ता न भवति। यतः पुरुषः द्रष्टा परन्तु अकर्ता, अतः पुरुषः साक्षी भवति। उच्यते साक्षी चेता केवलो निर्गुणश्च। पुरुषे दुःखत्रयस्य अभावः वर्तते। दुःखत्रयं दुःखजातम् अखिलम् अन्तःकरणस्य धर्मः, बुद्धेः धर्मः। पुरुषे न सन्ति ते। पुरुषे दुःखत्रयाभावात् पुरुषः केवलः इति उच्यते। पुरुषः केवलः, सुखरहितत्वात् दुःखरहितत्वात् च पुरुषः मध्यस्थः, उदासीनः भवति। सदैव सुखं सदैव दुःखम् इति नियमः नास्ति। सुखदुःखरहितः अपि समयः अस्ति,
सुखदुःखरहिता अपि अवस्था अस्ति, सा भवति मध्यस्थावस्था। पुरुषस्य किं तावत् स्वरूपम् उच्यते, प्रकृतिविपरीतं भवति। पुरुषः अत्रिगुणः, पुरुषः विवेकी, पुरुषः अविषयः, पुरुषः असामान्यः, पुरुषः चेतनः, पुरुषः अप्रसवधर्मी। पुरुषः गुणत्रयहीनः वर्तते, गुणत्रयातीतः वर्तते। पुरुषः कार्यजातेभ्यः भिन्नः वर्तते। पुरुषः विषयः नास्ति, पुरुषः एव विषयं प्रत्यक्षीकरोति, पुरुषः विषयी अस्ति। पुरुषः प्रत्येकं पुरुषः भिन्नः, अतः सः असामान्यः। पुरुषः चेतनः भवति, पुरुषात् न हि किञ्चित् उत्पद्यते, पुरुषः न हि किञ्चित् प्रसूते, अतः पुरुषः अप्रसवधर्मी भवति। पुरुषः अहेतुमत् भवति। पुरुषस्य हेतुः कारणं नास्ति, सः नित्यः भवति। पुरुषः व्यापी भवति, पुरुषः निष्क्रियः भवति, पुरुषः अनाश्रितः भवति, पुरुषः अलिङ्गः भवति, निरवयवः भवति, स्वतन्त्रः भवति। एतदखिलं पुरुषस्य स्वरूपं भवति। सांख्यकारिकायां तद् अनुकूलाः कारिकाः सुलभाः। पुरुषाः बहवः सन्ति। सांख्यमते प्रतिशरीरं पुरुषः भिन्नः, तस्मात् पुरुषाः बहवः। इदानीं पुरुषाः बहवः अस्मिन् पुरुषबहुत्वे काः युक्तयः उच्यते, जनन मरण करणानां प्रतिनियमात् अयुगपत् प्रवृत्तेश्च पुरुषबहुत्वं सिद्धं त्रैगुण्य विपर्ययात् चैव। जननं जन्म, मरणं मृत्युः, किञ्च करणम् इन्द्रियाणि, एतेषां प्रतिपुरुषं नियमः वर्तते, प्रतिपुरुषं भिन्नः, प्रतिपुरुषं भेदः वर्तते। यदा मम जन्म जायते न हि सर्वेषां जन्म तस्मिन्नेव काले जायते। यदा अहं म्रिये यदा, तदा न हि सर्वेषां मरणं भवति। यदा मम इन्द्रियाणां कार्यं भवति, मम इन्द्रियाणां क्षयः भवति, न हि सर्वेषाम् इन्द्रियाणां क्षयः भवति। अतः प्रतिपुरुषं जन्म मृत्यु किञ्च इन्द्रियाणां प्रतिनियमः यतः दृश्यते, अतः पुरुषाः भिन्नाः, प्रतिशरीरं पुरुषाः भिन्नाः। किञ्च अयुगपत् प्रवृत्तेः, यदा एव मम प्रवृत्तिः भवति तदा एव जगति विद्यमानानां सर्वेषां प्रवृत्तिः न दृश्यते। अतः अयुगपत् प्रवृत्तेः इदं सिद्ध्यति यत् प्रतिशरीरं पुरुषाः भिन्नाः। किञ्च त्रैगुण्य विपर्ययात् चैव, कदाचित् दृश्यते यत् ऊर्ध्वरेतसः योगिनः वर्तन्ते, देवाः वर्तन्ते, तेषु सत्त्वगुणस्य आधिक्यं वर्तते। अस्मादृशाः ये वर्तन्ते मानवाः, तेषु रजोगुणस्य आधिक्यं वर्तते। तिर्यग् योनिमध्ये ये वर्तन्ते पशवः पक्षिणः, तेषु तमोगुणस्य आधिक्यं वर्तते। अतः गुणत्रय विपर्यय दर्शनात् इदं सिद्धं यत् पुरुषाः बहवः सन्ति, न हि सर्वेषां समाना स्थितिः भवति। अतः सांख्यमते पुरुषाः बहवः, परन्तु पुरुषाः यथा पूर्वं नित्याः इत्यादिकम् उक्तं, तदपि मनसि निधेयम्। सांख्यदर्शने 25 तत्त्वानि सन्ति इति अस्माभिः पूर्वम् उक्तं। तर्हि पुरुषविषये प्रकृतिविषये आलोचनं जातं, पुरुषविषये आलोचनं जातम्। इदानीं सांख्यदर्शने 25 तत्त्वानि इति अस्माभिः पूर्वम् उक्तं किल। कानि तानि 25 तत्त्वानि उच्यते। सांख्यदर्शने प्रकृतिः इति एकं तत्त्वं, प्रकृतेः महत्तत्त्वं बुद्धितत्त्वम् उत्पद्यते। तर्हि प्रकृतेः महत्तत्त्वं, महत्तत्त्वात् अहङ्कारस्य उत्पत्ति, अहङ्कारात् पञ्च तन्मात्राणां, पञ्च महाभूतानां, किञ्च अहङ्कारात् पञ्च तन्मात्राणां किञ्च 11 इन्द्रियाणां समुत्पत्ति, पञ्च तन्मात्रेभ्यः पञ्च महाभूतानाम् उत्पत्ति। इदानीम् इयं या प्रकृतिः सा मूलप्रकृतिः इति उच्यते। महत्तत्त्वम् अहङ्कारः किञ्च पञ्च तन्मात्राणि, एतेषां नाम भवति प्रकृतिविकृति। एते
प्रकृतिरूपाणि कारणरूपाणि अपि सन्ति, किञ्च विकृतिः नाम कार्यरूपाणि अपि सन्ति। कथं तत्? इदानीं महत्तत्त्वं चिन्तयन्तु। महत्तत्त्वं तत् कीदृशं भवति? महत्तत्त्वं कार्यं भवति, विकृतिः भवति। कस्य? प्रकृतेः। किन्तु महत्तत्त्वं कारणमपि भवति। कस्य? अहङ्कारस्य। एवम् अहङ्कारः महत्तत्त्वस्य कार्यं भवति, पञ्चतन्मात्राणां कारणं भवति। पञ्चतन्मात्राणि अहङ्कारस्य कार्यं भवति, पञ्चमहाभूतानां कारणं भवति। अतः कार्यकारण उभयात्मकं भवति एतत् एतत् अखिलं नाम महत्तत्त्वम् अहङ्कारः पञ्चतन्मात्राणि च। अतः प्रकृतिविकृतयः इति उच्यन्ते एते। विकृतयः नाम यानि कार्यरूपाणि एव, कारणरूपाणि न सन्ति। कानि तानि? पञ्चमहाभूतानि, 11 इन्द्रियाणि च। इदानीं पञ्चतन्मात्राणि कानि? पञ्चतन्मात्राणि भवति शब्द स्पर्श रूप रस गन्धाः। एते स्थूलपदार्थानां सूक्ष्म सूक्ष्म अंशाः। स्थूलपदार्थानां सूक्ष्मांशाः भवन्ति एतानि तन्मात्राणि। एतेभ्यः तन्मात्रेभ्यः पञ्चमहाभूतानां समुत्पत्तिः। पञ्चमहाभूतानि कानि? पृथिवी, जलं, तेजः, वायुः, आकाशश्च। अहङ्कारात् 11 इन्द्रियाणि समुत्पद्यन्ते। तत्र पञ्चकर्मेन्द्रियाणि, पञ्चज्ञानेन्द्रियाणि, मनश्च। पञ्चकर्मेन्द्रियाणि कानि? वाक्, पाणिः, पादः, पायुः, उपस्थश्च। पञ्चज्ञानेन्द्रियाणि कानि? श्रोत्रं, त्वक्, अक्षि, जिह्वा, घ्राणं च। किञ्च 11तमं भवति मनः। तर्हि एवम् अत्र अस्माभिः 24 तत्त्वानि लब्धानि। तत्र एकः भवति मूलप्रकृतिः, 7 प्रकृतिविकृतयः, किञ्च 16 विकृतयः। साकल्येन 24। पुरुषः भवति अनुभयरूपः। सः प्रकृतिरूपः अपि नास्ति, विकृतिरूपः अपि नास्ति। अतः पुरुषः अनुभयरूपः इति कथ्यते। एवं समाकलय्य 25 तत्त्वानि सांख्यदर्शने अङ्गीक्रियन्ते। सांख्यदर्शने सत्कार्यवादः अङ्गीक्रियते। सत्कार्यवादः नाम कः? इदानीं कार्यजातं प्रकृतिम् अनुमापयति। कथम् अनुमापयति? यतः इदं कार्यजातं गुणत्रयात्मकम्, अतः तस्य कारणमपि गुणत्रयात्मकम् एव स्यात्। इदानीं यदि कार्यजातं कारणात् अत्यन्तं भिन्नं स्यात् तर्हि अनुमानं न शक्यते। इदानीं एका बालिका, किञ्च तया साकम् एका महिला गच्छति। उभयोः मुखसादृश्यं वीक्ष्य अहं कथयामि, अरे एषा बालिका तस्याः महिलायाः पुत्री वर्तते। इदानीं यदि कार्यकारणयोः सादृश्यं न स्यात्, कार्यकारणयोः साधर्म्यं न स्यात्, तर्हि कार्यात् कारणानुमानं न जायते। अतः नैयायिकमते, किञ्च वेदान्तमते, बौद्धमते कार्यात् कारणानुमानं दुःशकं भवति इति सांख्यवृद्धाः प्रतिपादयन्ति। अतः एते किं कथयन्ति? यत् सत्कार्यवादः अङ्गीक्रियते चेदेव तत् सम्भवति। यत् कार्यं कारणव्यापारात् पूर्वं कारणे तिष्ठति इति। तर्हि सत्कार्यवादः नाम कः? नाम कार्यं सत्, कार्यं तिष्ठति। कदा? कारणव्यापारात् पूर्वं। यदा कारणव्यापारः न जातः तदापि कार्यं तिष्ठति। कुत्र तिष्ठति? कारणे तिष्ठति। अतः कार्यं कारणव्यापारात् पूर्वं कारणे तिष्ठति इति यत् मतं तन्मतं भवति सत्कार्यवादः। तर्हि कारणव्यापारस्य का आवश्यकता? न कारणव्यापारेण कारणात् कार्यस्य अभिव्यक्तिः भवति। तर्हि चित्रेण पश्यामः। इदानीं मृत्तिका अस्ति। किं भवति मृत्तिकायाः? मृत्तिका यदा वर्तते तदा तस्मिन् घटः अस्ति वा? सांख्याचार्याः कथयन्ति आम्, मृत्तिकायां घटः अस्ति। कुतः अस्ति? न दृश्यते। आम् अस्ति, अनभिव्यक्ततया अस्ति। तस्य अभिव्यक्तिः न जाता।
सूक्ष्मतया अस्ति, अनभिव्यक्ततया अस्ति। यदा कारणव्यापारः मृत्तिकां चक्रोपरि संस्थाप्य विविध हस्तौ सञ्चाल्य यदा विशिष्टा कृतिः दीयते तदा तस्य घटस्य अभिव्यक्तिः भवति। तिले तैलमस्ति न वा आमस्ति, परन्तु अनभिव्यक्ततया अस्ति। यदा तिलस्य चक्रमध्ये पेषणं भवति, कारणव्यापारः भवति, तदा तैलस्य दर्शनं भवति। एवमेव इहापि। अतः घटः नाम कार्यं तत् कारणव्यापारात् नाम चक्रभ्रमणात् पूर्वमपि कारणे मृत्तिकायां वर्तते। अयं भवति सत्कार्यवादः। सत्कार्यवादे पञ्चयुक्तयः प्रतिपादिताः। कास्ताः पञ्चयुक्तयः उच्यते असदकरणात्, उपादानग्रहणात्, सर्वसम्भवाभावात्, शक्तस्य शक्यकारणात्, कारणभावात् च। तत्र उच्यते असद् अकरणात्। यद् असत्, यत् नास्ति तस्य उत्पादनं कर्तुं न शक्यते। इदानीं शशशृङ्गं नास्ति, अतः केनापि तस्य उत्पादनं कर्तुं न शक्यते। इदानीं कार्यमस्ति चेत् तदवश्यं कारणव्यापारात् पूर्वमपि कारणे अस्ति, नो चेत् तस्य उत्पादनं कर्तुं न शक्यते। न हि सिकताभ्यः तैलम् उत्पद्यते। सिकता नाम सैण्ड्, मरुभूमौ यद् लभ्यते, सिकतायाः पेषणेन तैलं न भवति। कुतः? यतः सिकतायां तैलं नास्ति। गोषु दुग्धं वर्तते, तस्मादेव दोहनेन लभ्यते, नो चेत् न लभ्येत। अतः अवश्यमेव कारणव्यापारात् पूर्वं कार्यं कारणे अस्ति इति अङ्गीकरणीयम्। किञ्च उपादानग्रहणात् इति द्वितीया युक्तिः। उपादानं नाम कारणम्। उपादानानाम् अवश्यमेव कार्येण सह सम्बन्धः अस्ति। मृत्तिकायाः घटेन सह अवश्यं सम्बन्धः अस्ति, अतः मृत्तिकायाः घटः उत्पद्यते, न हि मृत्तिकायाः पटः उत्पद्यते। तन्तुभिः साकं पटस्य अवश्यं सम्बन्धः अस्ति कारणव्यापारात् पूर्वं, नो चेत् पटात्, नो चेत् तन्तुभ्यः पटस्य उत्पत्तिः न स्यात्। कार्यसम्बन्धयुक्तं कार्यसम्बद्धमेव कारणं कार्यमुत्पादयति इति नियमः। सम्बन्धश्च द्विनिष्ठः यदि उच्यते कारणव्यापारात् पूर्वं घटेन सह मृत्तिकायाः सम्बन्धः अस्ति तर्हि तदा मृत्तिका अस्ति इति अङ्गीकरणीयं भवति। अतः कारणव्यापारात् पूर्वमपि कार्यमस्ति इति अङ्गीकरणीयम्। ततः उच्यते सर्वसम्भवाभावात्, न हि सर्वस्मात् कारणात् सर्वस्य उत्पत्तिः भवति। कस्मात् कस्माच्चित् कारणात् कस्यचित् वस्तुनः उत्पत्तिः भवति। अतः अवश्यं कारणव्यापारात् पूर्वं कार्यमस्ति इति अङ्गीकरणीयम्। शक्तस्य शक्यकरणात्, शक्तिविशिष्टं कारणं कार्यम् उत्पादयति। शक्तिश्च कार्यसम्बन्धयुक्ता। इदानीं यदि कारणव्यापारात् पूर्वं शक्तिः अस्ति तर्हि अवश्यं कार्येण सह तस्य सम्बन्धः अपि अङ्गीकरणीयः। अतः कारणव्यापारात् पूर्वं कार्यमपि अस्ति, नो चेत् सम्बन्धः न शक्यते। अतः कारणव्यापारात् पूर्वम् अनयापि युक्त्या कार्यमस्ति इति प्रतिपाद्यते। अपरमुच्यते कारणभावात्, कारणकार्ययोः तादात्म्यं वर्तते, कार्यकारणयोः अभेदः वर्तते। अतः कारणव्यापारात् पूर्वमपि कार्यं सुतराम् अस्ति इति अङ्गीकरणीयम् इति सत्कार्यवादसाधकाः हेतवः वर्तन्ते। सांख्यदर्शने प्रमाणत्रयम् अङ्गीक्रियते। प्रत्यक्षम्, अनुमानं, शब्दश्च। एतेषां मते प्रमाणं नाम किं? प्रमायाः करणं भवति प्रमाणं। का नाम प्रमा? बोधश्च पौरुषेयः फलं प्रमा, तत्साधनं प्रमाणमिति सांख्यतत्त्वकौमुद्याम् उच्यते। चैतन्य प्रतिबिम्बिता बुद्धिवृत्ति। यदा अहम् एकं घटं पश्यामि तदा घटविषयिणी चित्तवृत्तिः भवति। मम चित्तं घटदेशं प्रति गच्छति, घटाकारं धत्ते, घटविषयिणी चित्तवृत्तिः भवति। सा चित्तवृत्तिः यदा चैतन्ये प्रतिबिम्बिता भवति तत् बुद्धि प्रतिबिम्बितं चैतन्यं, बुद्धौ प्रतिबिम्बिता यत् चैतन्यं
तच्चैतन्यं भवति प्रमा। कथम्? प्रमाणं नाम किं तर्हि? सा चित्तवृत्तिः भवति प्रमाणम्। प्रमाणं तावत् असन्दिग्ध अविपरीत अनधिगत विषया चित्तवृत्ति। कस्मिन् विषये चित्तवृत्ति? असन्दिग्ध विषये, यस्मिन् विषये सन्देहः नास्ति, अविपरीत, यत्र विपरीत बोधः नास्ति। नाम शुक्तौ रजतस्य दर्शनं न भवति, शुक्तौ शुक्तेः एव दर्शनं भवति। अनधिगत विषया च भवति, यः विषयः पूर्वं न अधिगतः, तादृश विषये चित्तवृत्तिः भवति प्रमाणम्। अत्र च द्रष्टव्यं, सांख्यानां प्रमाणं भवति ज्ञानात्मकम्। न्यायदर्शने यज् ज्ञानं सांख्यदर्शने तदेव प्रमाणरूपेण अङ्गीक्रियते। न्यायदर्शने अनुव्यवसाय रूपेण यद् अङ्गीक्रियते, सांख्यदर्शने तदेव प्रमारूपेण अङ्गीक्रियते। यथा तत्रैव पुरुषसम्बन्धः। अतः पौरुषेयः बोधः प्रमा इति उच्यते। प्रमाणं त्रिविधं, प्रत्यक्षम्, अनुमानं, शब्दः च। तत्र प्रत्यक्षस्य लक्षणं प्रतिविषयाध्यवसायो दृष्टम्, अनुमानस्य लक्षणं भवति अनुमानं लिङ्गलिङ्गिपूर्वकं, तच्च त्रिविधं भवति, पूर्ववत् शेषवत् सामान्यतो दृष्टं च। आप्तश्रुतिः आप्तशब्दः, श्रुतिश्च वाक्यजनितं वाक्यार्थज्ञानं। सामान्यतः एतत् मनसि स्थापयन्तु। सांख्यदर्शने प्रमाणत्रयं, प्रत्यक्षम्, अनुमानं, शब्दश्च। सांख्यदर्शने प्रमा नाम पौरुषेयः बोधः प्रमा भवति, प्रमाणं च असन्दिग्ध अविपरीत अनधिगत विषया चित्तवृत्ति। अतः अस्माभिः अस्मिन् वर्गे किं ज्ञातम् इति चेत्, अस्माभिः अस्मिन् वर्गे सांख्यदर्शनस्य यानि मूलानि तत्त्वानि, तेषां सर्वेषां तत्त्वानां सम्यक् रूपेण सामान्यतः विहङ्गमदृष्ट्या आलोचनं कृतं वर्तते। उत्तरत्र काले अस्माभिः अस्मिन् विषये विस्तारेण आलोचनं करिष्यते। यदि भवतां प्रश्नः स्यात् तर्हि अस्मिन् ईमेल् मध्ये तत् प्रेषयितुं शक्यते, अस्माभिः तदा उत्तरं दीयते। धन्यवादाः सर्वेभ्यः। धन्यवादाः NIOS सङ्घे विद्यमानेभ्यः कार्यकर्तृभ्यः, ये मम कृते एतम् अवसरं कल्पितवन्तः। नमस्कारः। थैंक यू सर।